येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। पूर्वादिनिः इति सूत्रपर्यन्तं वयं पठितवन्तः। सत्यं न? आम्। सपूर्वाच्च इति सूत्रमस्ति। अर्थात् पूर्वशब्दादपि भवति। पूर्वशब्दः यदि अन्ते भवति तादृशशब्देभ्यः अपि भवति इति सपूर्वात् पूर्वशब्दादपि इनि प्रत्ययः भवति। यथा पूर्वशब्दात् इनि भवति चेत् पूर्वी इति शब्दः जातः। सपूर्वाच्च इति अर्थात् अन्य कस्यापि शब्दः शब्दः सपूर्वाच्च तर्हि तत्र कृतपूर्वीकटम् इति तस्य उदाहरणमस्ति। कृतपूर्वीकटम् इति एकनिमेषः कृतपूर्वीकटम् इत्यत्र यद् वक्तव्यमस्ति भवन्तः तत्सर्वं कर्तृकर्मणोः कृति इति सूत्रं पश्यतु। तत्र आगतमस्ति तद् भवन्तः पठितवन्तः सन्ति सर्वं। तेन कारणेन इदानीं सद्य तस्मिन् विषये अहं विवरणं न करिष्यामि, अग्रे गच्छामि। तदागतः विषयः अस्ति विभक्तिकारकप्रकरणे भवद्भिः पठितमस्ति। तत्र किञ्चित् विवरणमस्ति, तद् भवन्तः द्रष्टुं शक्नुवन्ति। कर्तृकर्मणोः कृति इति सूत्रं पश्यतु। अनन्तरं संशयः अस्ति चेत् पृच्छतु, तदा उत्तरं वदामि। इष्टादिभ्यश्च इति सूत्रम्। इष्टादिभ्यश्च इति सूत्रे किमस्ति? इष्टादिभ्यश्च इति गणः अस्ति। इष्टादिगणः अस्ति। तस्मिन् गणे ये शब्दाः भवन्ति तेभ्यः किं भवति इति उक्तं तत्र। तेभ्यः अपि इनि प्रत्ययः भवति इष्टादिभ्यश्च इति। इष्टादिगणपाठः एकवारं द्रष्टव्यः अस्ति। विनयादिभ्यष्ठक् किञ्चित् मम गौवदिनेभ्यः पुस्तकेन सह सम्बन्धः नष्टः इति कृत्वा अहं कुत्र मार्क् कृत्वा स्थापितवान् आसम्। इष्टादिभ्यो अस्तु, भवन्तः अनन्तरं पश्यन्तु। तत्र गणः गणपाठे तु न दृश्यते, कुत्रचित् मम पेज् इतस्ततः गतम्। इदानीं पञ्चमाध्याये वयं स्मः खलु। पञ्चमाध्यायस्य द्वितीयपादे, रैट्, पञ्चमाध्यायस्य द्वितीयपादः। पञ्चमाध्यायस्य द्वितीयपादे 88। अस्तु। इष्टपूर्त उपासादित निकथित परिगतित परिवादित निकथित निषादित निपठित इत्यादि शब्दाः इष्टादि गणपठित शब्दाः तेभ्यः शब्देभ्यः इति अर्थः। तेभ्यः शब्देभ्यः इष्टादिभ्यः तृतीयान्तेभ्यः अनेन इत्यर्थे
इनिः स्यात् इत्यर्थः। अनेन इत्यर्थे, अनेन इत्यर्थे भवति। अर्थात् प्रथमा समर्थ इष्टादि प्रातिपदिक इष्टादि गणपठित अनेन इत्यर्थे अनेन इत्यर्थे इनि प्रत्ययः स्यात्। यदा उदाहरणं यदा इष्टम् अनेन, इष्टम् अनेन, किसी कोऽपि व्यक्तिः यागं कृतवान्, इष्टम्, इष्टमिति यागं कृतवान् इति इष्टं यज् धातु, तस्य यज् धातोः प्रत्ययान्तः शब्दः इष्टम् अनेन इति इष्टशब्दात् इनि प्रत्ययः भवति। इष्टशब्दात् इनि प्रत्ययः भूत्वा इष्टिन् इति शब्दः भवति। अर्थात् इष्टिन् इत्युक्ते इष्टम् अनेन इति इष्टिन्। तस्य प्रथमा एकवचने इष्टि इति रूपं भवति। इष्टि, इष्टिनौ, इष्टिनः। एवमेवं पश्यतु, अधीतम् अनेन इत्यर्थे अधीति इति शब्दः भवति। अधीतिन् इति शब्दः भवति मूलशब्दः, अधीतिन् इति भवति मूलशब्दः, तदनन्तरम् अधीति इति शब्दः भवति। एवं तत्र इष्टादिभ्यश्च इति सूत्रस्य विवरणमस्ति। इष्टादिभ्यः तृतीयान्तेभ्यः किं भवति? अनेन इत्यर्थे इनि प्रत्ययः, इनिः स्यात् इति सूत्रार्थः। तत्र सूत्रार्थः तु मनोरमायां दत्तमस्ति। मनोरमायाम् अस्ति तत्र। अनेन इत्यर्थे इनि प्रत्ययः स्यात् इत्यर्थः। एवं सूत्रार्थः अस्ति। रैट्, तावदेव अस्ति तस्मिन् विषये। तदनन्तरं पुनः अग्रे गच्छामः चेत् छन्दसि परिपन्थि परिपरिणौ पर्यवस्थातरि इति। छन्दसि परिपन्थि परिपरिणौ पर्यवस्थातरि इति सूत्रम्। परिपन्थि परिपरिणौ पर्यवस्थातरि। छन्दस् परिपन्थिन् परिपरिन् इति शब्दद्वयं निपात्यते। छन्दसः विषयः एषः। वस्तुतः तेन एतस्य सूत्रस्य वस्तुतः अत्र साङ्गत्यं नास्ति। एतद् वैदिकविषयः, वैदिकप्रकरणे कर्तुं शक्यमासीत्। तेन कारणेन अत्र वस्तुतः वैदिकप्रक्रिया इति भागः भिन्नः अस्ति। तर्हि तत्र कौमुद्यां तत्र भिन्नः भागः अस्ति। तर्हि तत्र वस्तुतः एतद् व्याख्यातुं योग्यमासीत् इति मनोरमाकारः अत्र कथयति च। इदं सूत्रं वैदिकप्रक्रियायामेव व्याख्यातुम् उचितम् इति पश्यतु। अत्र मनोरमाकारः स्पष्टं तत् कथयति। तर्हि अत्र परिपन्थिन् परिपरिन् एतौ शब्दौ छन्दसि निपात्यते पर्यवस्थातरि वाच्ये इति। पर्यवस्थातरि वाच्ये निपात्यते, पर्यवस्थातिरि तत्र शब्दद्वयम्। पर्यवस्थाता इत्युक्ते वस्तुतः सामान्यार्थः तु शत्रु इति अस्ति। पर्यवस्थाता इत्युक्ते प्रतिपक्षी अथवा बलवान् प्रतिपक्षी इत्यादि अर्थः भवति। परन्तु सर्वदा तथा एवं नास्ति। अत्र तु यदा मार्गस्य अवरोधकः अपि भवति, सोऽपि तत्र अर्थः भवति। परिपन्थिन् इत्युक्ते मार्गस्य अवरोधकः, अथवा किं वदामः, मार्गे यः चौर्यं कर्तुं तिष्ठति खलु, यदा चोराः भवन्ति, तादृशाः अपि तत्र तस्मिन् अर्थे भवन्ति। एते सर्वे एतस्य अर्थः भवति। परन्तु एतत् वैदिकप्रयोगः, लोके एतस्य प्रयोगः तथा नास्ति। तत्र पश्यतु, पर्यवस्थादृशब्दात् इनि प्रत्ययः भवति। पर्यवस्थादृशब्दात् इनि प्रत्यये
अवस्थातृशब्दस्य पन्थादेशे च परिपन्थिन् शब्दः निपात्यते। पश्यतु, तत्र मनोरमायां दत्तं कथं एतस्य प्रक्रिया कथं भवति इति। प्रक्रिया नास्ति एषा, वस्तुतः केवलं तस्य कथं निपातनं। पर्यवस्थातृशब्दात् इनि प्रत्यये, तथा पर्यवस्थात् इति शब्दः अस्ति, परि इति अवस्थातृ, तत्र अवस्थातृ इति भागस्य स्थाने किं भवति, पन्थादेशः भवति। पन्थादेशः तर्हि परिपन्था इन् परिपन्थिन् इति शब्दः भवति। अवस्थातृशब्दस्य स्थाने पन्थ इति शब्दस्य आदेशः भवति। परिपन्थिन् इति। एवं अपरः शब्दः अपि अस्ति, पश्यतु। पर्यवस्थातृशब्दादि इनि प्रत्यये अवस्थातृशब्दस्य पर अवस्थातृशब्दस्य अवस्थातृशब्दस्य पर इति आदेशः। तर्हि पर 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 इन् परपरिन् इति, परपरिन् इति भवति। एतत् पश्यतु, परिवस्थातृ इनि प्रत्यये अवस्थातृशब्दस्य पर पर इति आदेश इत्यादेशे परि परिपरिन् इति शब्दः भवति। माविदन् परिपन्थिनः मात्वा परिपरीविदत् इति श्रुतौ उदाहरणम् इति अस्ति। वेदे एतस्य उदाहरणमस्ति। माविदन् परिपन्थिनः मात्वा परिपरीविदत् इति तत्र प्रयोगद्वयं श्रुतौ वेदे कथं प्रयोगः अस्ति इति तद् दर्शितमस्ति। तत्र वैदिकप्रयोगः इति कृत्वा वयम् एतावत् ज्ञात्वा वयम् अग्रे गच्छामः। इदं सूत्रं वैदिकप्रक्रियायामेव व्याख्यातुम् उचितम् इति आचार्यस्य मतम् अस्तु नाम। तर्हि शब्दद्वयं निपातितं। परिपन्थिन् इति शब्दः, परिपरिन् इति शब्दः, एवं शब्दद्वयं तत्र। अनुपद्यन्वेष्टा इति अग्रिमं सूत्रम्। अनुपद्यन्वेष्टा इति अनुपदं नाम पदस्य पश्चात् अनुपदम्। पदस्य पश्चात् अनुपदम्। पदस्य पश्चात् अनुपदम्। एक मिनिट।
पदस्य पश्य रैट् पदच्छेदः एवं भवति किं भवति अनुपदी अन्वेष्टा इति द्विपदं सूत्रम् अनुपदी अन्वेष्टा इति द्विपदं सूत्रं तत्र इनिः इति अत्रापि इनिः इति विषयः इनि इति अनुवर्तते तद्यथाः ज्ञाप्रातिपदिकात् साक्षात् तो इधर क्या बोलते हैं अनुपद शब्दः अस्ति तत्र अनुपद शब्दाद् इनि प्रत्ययः भवति अनुपदी इति शब्दः तत्र सर्वे निपातित शब्दाः एते सर्वे अनुपदम् इत्यस्मात् अन्वेष्टरि अर्थे इनि प्रत्ययः निपात्यते इति सूत्रस्य अर्थः तत्र किमपि नास्ति सर्वे वस्तुतः निपातितानि रूपाणि भवन्ति अत्र पश्यतु अत्र लिखितमस्ति अनुपदम् इत्यस्मात् अन्वेष्टरि अर्थे इनि प्रत्ययः स्यात् इत्यर्थः अनुपदी इति शब्दः यः गामन्विष्य भ्रमणं करोति सः अनुपदी इति उच्यते तदेव अनुपदम् अन्वेष्टा गवाम् अतः तस्य पृष्ठतः एवमपि भवितुमर्हति चारणार्थं गवां समूहं स्वीकृत्य चारणार्थं गच्छन्ति सः अनुपदं गच्छति खलु तस्य पृष्ठतः तदपि अनुपदी भवितुमर्हति अनुपदं यदा अनुपदम् अन्वेष्टा इत्यर्थः अनुपदी इति शब्दः इत्युक्ते गोपालः इत्यर्थः यः गोपालः भवति सः अनुपदी अस्ति किमस्ति तर्हि अनुपदम् अन्वेष्टा अनुपदम् इत्यस्मात् अन्वेष्टरि अर्थे इनि प्रत्ययः निपात्यते पदस्य पश्चात् अनुपदम् अर्थात् स्टेप बाय स्टेप तथवा अनुपदम् इत्युक्ते स्टेप बाय स्टेप पदस्य पश्चात् अनुपदम् पश्चादर्थे अव्ययीभावः अनुपदमिति अव्ययीभावः सप्तम्या अम्भावः अस्तु अनुपदम् इत्यस्मात् तावदेव अस्ति मनोरमायाम् अन्यत् किमपि नास्ति विशेषतया किमपि नास्ति सो अनुपदी गवाम् इत्युक्ते यः साक्षादर्थः गोपालः अनुपदी साक्षात् द्रष्टरि संज्ञायाम् इति अग्रिमं सूत्रम् साक्षात् द्रष्टरि संज्ञायाम् साक्षात् द्रष्टरि संज्ञायाम् इनिः इति अनुवर्तते तद्धिताः प्राक् इत्यादि सर्वं यदा भवति तत्र कथमस्ति मनोरमायां पश्यतु साक्षात् इत्यव्ययम् इह शब्दस्वरूपपरम् इति तत्र पश्यतु साक्षात् इत्यव्ययम् इह शब्दस्वरूपपरं लुप्तपञ्चमीकं साक्षात् इति साक्षात् इत्यव्ययात् द्रष्टरि अर्थे इनिः स्यात् इत्यर्थः साक्षात् इति शब्दः अव्ययः शब्दः तस्मात् द्रष्टरि अर्थे द्रष्टरि अर्थे इनिः स्यात् इत्यर्थः इनिः स्यात् इनिः स्यात् सो साक्षी इति शब्दः भवति साक्षी इत्युक्ते किमस्ति साक्षी इत्युक्ते यः कर्मणि स्वयं न व्याप्रियते
किन्तु कर्म क्रियमाणं पश्यति सोऽयं साक्षी इत्युच्यते। विट्नेस्, साक्षी इत्युक्ते विट्नेस् भवति खलु। तस्य विवरणं नाम किमस्ति? यः कर्मणि स्वयं न व्याप्रियते। अत्र एतदेव पठन् अस्मि, पश्यतु। यः कर्मणि स्वयं न व्याप्रियते किन्तु कर्म क्रियमाणं पश्य, वयं वदामः न, भगवान् सर्वस्य साक्षी अस्ति इति वयं वदामः न, तद्वत् यः कर्मणि स्वयं न व्याप्रियते किन्तु कर्म क्रियमाणं पश्यति सोऽयं साक्षी इत्युच्यते। साक्षादित्य अव्ययात् इनि प्रत्ययः अव्ययानाम् अम्भमात्रे इति टिलोपः, तावदेव साक्षी इति टिलोपः भवति। साक्षादिति शब्दः भवति, साक्षादिति शब्दस्य टिलोपः भवति। तर्हि साक्ष इन् साक्षिन् इति शब्दः भवति। प्रथम एकवचने साक्षी इति भवति, साक्षी इति शब्दः। साक्षी इति विवरणं, तत्र शब्दस्य अर्थः तु दीर्घः। साक्षी इति शब्दः बहु लघु अस्ति, लघुशब्दः, परन्तु तस्य विवरणं तु बहु दीर्घं विवरणम् अस्ति। यः कर्मणि स्वयं न व्याप्रियते किन्तु कर्म क्रियमाणं पश्यति सोऽयं साक्षी इत्युच्यते इति तादृशविवरणमस्ति। अस्तु, अग्रिमं सूत्रं किमस्ति? क्षेत्रीयच् परक्षेत्रे चिकित्स्यः। क्षेत्रीयच् परक्षेत्रे चिकित्स्यः। विचित्ररूपाणि भवन्ति अत्र। क्षेत्रीयच् परक्षेत्रे चिकित्स्यः। क्षेत्रीय इत्युक्ते व्याधि, क्षेत्रीय इत्युक्ते व्याधि अस्ति। शरीरान्तरे करणार्थं योग्यम् इति अर्थः, चिकित्सार्थं योग्यं तादृशः रोगः इति क्षेत्रीय इति शब्दस्य शरीरान्तरे इति। तत्र मनोरमं पश्यतु एकवारं। परम् अन्यत्, परं नाम अन्यत् क्षेत्रं, शरीरं परक्षेत्रं। परक्षेत्रम् इत्युक्ते अन्यत् शरीरम् इत्यर्थः। परम् अन्यत् क्षेत्रं शरीरं परक्षेत्रं। चिकित्स्यः प्रतीकार्यः, हितेः व्याधि प्रतीकारे इत्युक्ते चिकित्स्यः नाम प्रतीकार्यः, अवश्यं चिकित्सा करणीया इत्यर्थे। परक्षेत्र शब्दात् सप्तम्यन्तात् चिकित्स्य इत्यर्थे खच् प्रत्ययः स्यात्। खच् परशब्दस्य लोपश्च निपात्यते। निपातनम् अत्रापि किमस्ति? कस्मिन् अर्थे भवति? तदा एवमस्ति, आमरणं यः रोगः भवति तत् कदापि सम्यक् भवितुं नार्हति, तादृश व्याधि, तदेव परक्षेत्रे चिकित्स्यः इत्युच्यते। तस्मिन् अर्थे क्षेत्रीय इति शब्दः भवति, क्षेत्रीय इति शब्दः भवति। परक्षेत्रे क्षेत्रीयः व्याधिः, क्षेत्रीयः व्याधिः इति। परक्षेत्रे चिकित्स्यः इत्यर्थः। परक्षेत्रे चिकित्स्यः। अन्यत् शरीरं परक्षेत्रम्।
अर्थात् तस्य आशयः एवमस्ति भोः, तत्र परक्षेत्रे सम्यक् भवति इत्युक्ते किमस्ति? तदेव अहं किञ्चित् मनोरमायां किमपि अस्ति वा इति पश्यन् अस्मि। किमपि नास्ति। एवमस्ति, अस्मिन् शरीरे एतस्य रोगस्य परिहारः तु न भवति, तर्हि अग्रिमे शरीरे भवेत् कदाचित् इति। अर्थात् मरण इत्युक्ते तस्य आशयः अग्रिमे शरीरे किं मरणानन्तरं कदाचित् आत्मनः पुनर्जन्म भवति इत्यादिकं पुस्तकेषु दृश्यते, परन्तु पूर्वजन्मानन्तरम् अग्रिमजन्मनि रोगेण सह पुनः भवति इति तु नास्ति तत्र। तर्हि एवं तस्य आशयः एवमस्ति, एतत् मरणपर्यन्तम् अस्य रोगस्य चिकित्सा नास्ति इति, तद् मरणपर्यन्तं मरणान्तं भवति इति, तादृश रोगः अस्ति क्षेत्रीयः इति। क्षेत्रीयः इति तथा तस्य अर्थः स्वीकर्तव्यः। तदेव किञ्चित् पश्यन् अस्मि पुस्तके किमपि विवरणमस्ति वा इति, तथा किमपि नास्ति। परक्षेत्रशब्दः, मूलशब्दः परक्षेत्र इति शब्दः। परक्षेत्रशब्दात् खच् प्रत्ययः, खच् प्रत्ययः निपातनम् एतत् सर्वं। परक्षेत्र खच्, खच् प्रत्ययः भवति चेत् तस्य ख इत्यस्य स्थाने इ आदेशः भवति, इ आदेशः भवति। तर्हि परक्षेत्र इ, पर इत्यस्य लोपः भवति, तर्हि क्षेत्र इय, इय क्षेत्र इय क्षेत्रीय। क्षेत्र इय क्षेत्रीय। अग्रिमं पुनः किम् अस्ति? एतत् तावदेव अस्ति, एतस्य तावदेव। अग्रे अग्रिममपि एवमेव निपातनम् अस्ति। इन्द्रियमिन्द्रलिङ्गमिन्द्रदृष्टमिन्द्रजुष्टमिन्द्रसृष्टमिन्द्रदत्तमिति वा इति अग्रिमं सूत्रम्। खच् प्रत्ययः निपात्यते अत्र। इन्द्रियशब्दः, इन्द्रियशब्दः एतेषु सर्वेषु अर्थेषु भवन्ति। इन्द्रलिङ्गम्, इन्द्र इति तत्र वदामि, तत्र इन्द्रेण सह कोऽपि सम्बन्धः अत्र नास्ति। यदा इन्द्र इत्युक्ते आत्मा इत्यर्थः, इन्द्र इत्युक्ते आत्मा इत्यर्थः। यदा तस्मादेव इन्द्रियम् इति, यदा इन्द्रियम् इति वयं शब्दं वदामः खलु, इन्द्रलिङ्गम् इत्याद्यर्थेषु इन्द्रियम् इति भवति। अर्थात् इन्द्रलिङ्गम्, इन्द्रं यदा आत्मा अस्मिन् अस्ति इति सूच्यते, इन्द्रस्य लिङ्गं सूचना, तर्हि तदर्थम् इन्द्रिय इति शब्दः। इन्द्रदृष्टम् इत्यर्थे इन्द्रिय इति शब्दः, इन्द्रजुष्टम् इत्यर्थे इन्द्रिय, इन्द्रसृष्टम् इति तदेव। इन्द्रियम् इन्द्रलिङ्गम् इन्द्रदृष्टम् इन्द्रजुष्टम् इन्द्रसृष्टम् इन्द्रदत्तम् इति वा। इन्द्रिय शब्दस्य निष्पत्तिं करोति तत्र निपातनद्वारा। तत्र अनेकेषु अर्थेषु इन्द्रिय शब्दस्य प्रयोगः भवति, अनेकेषु अर्थेषु इन्द्रिय शब्दस्य प्रयोगः भवति। प्रथमं तत्र इन्द्रलिङ्गम् इत्यर्थे इन्द्रिय शब्दः, इन्द्रदृष्टम् इत्यर्थे इन्द्रिय शब्दः, इन्द्रजुष्टम् इत्यर्थे इन्द्रिय शब्दः, एवमेवम् इन्द्रसृष्टम्, तदनन्तरं पुनः इन्द्रदत्तम्। तर्हि इन्द्रशब्दात् खच् प्रत्ययः भवति। इन्द्र नाम इन्द्र आत्मा, तस्य लिङ्गं करणेन कर्तुः अनुमानात्, लिङ्गमिति करणम् इति करणं प्रकारार्थम् इन्द्रेण दुर्जयम् इति इन्द्रियम् इति व्युत्पत्ति। इन्द्रेणापि दुर्जयम्, इन्द्रेण दुर्जयम् इति इन्द्रियम् इत्यपि अस्ति।
इन्द्रेण दुर्जयम् इन्द्रियम् इति साधयितुम् एवं भिन्न भिन्न अर्थेषु वाचस्पत्य पुस्तके इन्द्रशब्द विषये अधिकं विवरणमस्ति। वाचस्पत्यं पश्यतु, शायद दश वा 15 पुटानि इन्द्रशब्दस्य विवरणमस्ति। तत्र भिन्न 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 अर्थेषु इन्द्रशब्दस्य विवरणमस्ति। अस्तु, वयं शब्दस्य प्रक्रियां पश्यामः। इन्द्रशब्दात् खच् प्रत्ययः भवति, खच् प्रत्ययस्य इय आदेशः भवति, इन्द्र इय, अनन्तरम् अकारस्य लोपः, इन्द्र इय इन्द्रिय इति इन्द्रियशब्दस्य व्युत्पत्तिः भवति। इन्द्रलिङ्गम् इत्याद्यर्थेषु इन्द्रियमिति भवति। इन्द्रशब्दात् यथा योगं षष्ठी तृतीयान्ताद् लिङ्गम् इत्याद्यर्थेषु खच् निपात्यते इति यावत् इन्द्र आत्मा इति। तत्र पश्यतु, तत् किञ्चित् भिन्न भिन्न श्रुतिवाक्यानि उदाहरणानि दत्तानि सन्ति। स एतमेव पुरुषं ब्रह्मतमम् अपश्यदिदम् अदर्शमिदम् इति तस्मादिदन्द्रो नाम इदन्द्रोह वै नाम तमिदिन्द्रं सन्तमिन्द्रम् इत्याचक्षते इति श्रुतेरिति भावः। एतत् सर्वम् इदानीं विवरणं न करिष्यामि, सर्वं भवतु। तत्र इन्द्रशब्दस्य विवरणमेवमेवम् अस्ति। परन्तु तत्र किं किमस्ति, इन्द्रलिङ्गमिति एकः शब्दः अस्ति करणार्थे। तस्य लिङ्गम् इति अस्ति आत्मनः अनुमापकं लिङ्गत्वम् उपपादयति करणेनेति। चक्षुरादि इन्द्रियान् किञ्चित् कर्त्रधिष्ठितं भवितुम् अर्हति करणत्वात्। त्यजतु, तत्सर्वं त्यजतु। इदानीं केवलम् अस्माकं प्रक्रिया द्रष्टव्या। इन्द्रशब्दस्य तावदेव अत्र द्रष्टव्यमस्ति, अन्यत् सर्वं त्यजतु। प्रकारार्थम् इन्द्रेण दुर्जयं तावत् पर्यन्तं पर्याप्तं। तर्हि एतेषु अर्थेषु इन्द्रियशब्दः अस्ति इति अर्थः। तावदेव स्वीकृत्य वयम् अग्रे गच्छामः। इन्द्रेण दृष्टम् आत्मना अनुभूतम् इत्यर्थे इन्द्रद्रष्टम् इति शब्दः अस्ति। प्रथमम् इन्द्रलिङ्गम् इति उक्तं, तद् मया उक्तम्। इन्द्रलिङ्गम् इत्युक्ते आत्मनः अनुमापकं बाह्यचिह्नम्, आत्मनः अनुमापकं बाह्यचिह्नम् इति इन्द्रस्य लिङ्गम्। आत्मना अनुभूतम् इति इन्द्रेण दृष्टम्, इन्द्रदृष्टम्। इन्द्रेण सृष्टम्, आत्मना रचितम्। तत्र इन्द्रेण सृष्टम् इति। इन्द्रेण जुष्टम्, आत्मना सेवितम् इत्यर्थे, आत्मना सेवितम् इत्यर्थे इन्द्रेण जुष्टम् इति इन्द्रजुष्टम्। इन्द्रेण दत्तम् इत्यर्थे इन्द्रेण दत्तम् इति इन्द्रदत्तम् इति। सामान्यतः एवम् इन्द्रियशब्दस्य एतेषु अर्थेषु प्रयोगः अस्ति। सामान्यतः वेदेषु श्रुतिषु एवं प्रयोगः भवति। परन्तु लोके तु इन्द्रियशब्दः चक्षुरादि इन्द्रियादिषु अर्थेषु रूढिः अस्ति। लोके तु भिन्नार्थेन अस्ति। लोके तु इन्द्रियशब्दः कस्मिन् एतत् किं वदामः, चक्षुरादि इन्द्रिय इत्यर्थे रूढः अस्ति लोके। तावदेव वैदिकविषयः। एतत् वस्तुतः किमर्थम् अत्र दत्तम् इति अहमपि न जानामि। एतत् सर्वं वैदिकस्वरप्रक्रियायां ददाति चेत् योग्यम्। तदस्य अस्ति अस्मिन् इति मतुप्।
तदस्य अस्ति अस्मिन् इति मतुप् मतुप् प्रत्ययान्त विधायकं सूत्रम् मतुप् प्रत्यय विधायकं तदस्य अस्ति अस्मिन् इति मतुप् तत् अस्य अस्ति अस्मिन् इति मतुप् अहम् एवं पश्यामि इदानीं एकनिमेषः किञ्चित् मम अद्य मैनेजमेंट काउन्सिल मीटिंग भवान् तत् रेकॉर्डिंग समापयतु।